मित्राणि अत्र उपस्थितानां भवतां समेषां स्वागतं वर्तते। अद्य व्याकरणे कृत्प्रत्ययाः इत्यस्मिन् विषये वयं येषु विषयेषु विचारणां विधास्यामः ते विषयाः सन्ति। क्त्वा प्रत्ययः कदा भवति, क्त्वा प्रत्ययः कस्मिन् अर्थे भवति, क्त्वा प्रत्ययः कस्मात् धातोर्भवति, अस्मिन् प्रत्यये कानि कानि कार्याणि धातोर्भवन्ति, क्त्वा प्रत्यये सिद्धरूपाणि कीदृशानि भवन्ति। एतेषु विषयेषु अस्मिन् पाठे विस्तरेण विचारो विधास्यते अस्माभिः। सर्वप्रथमं क्त्वा प्रत्ययः कदा भवति इत्यस्मिन् विषये विचार्यते। यदा एकस्मिन् वाक्ये एककर्तृक् क्रियाद्वयप्रयोगो भवति तदा धातोः क्त्वा प्रत्ययो भवति। यथा देवदत्तः विद्यालयं गच्छति, देवदत्तः पठति इति वाक्यद्वयं वर्तते। अत्र कर्ता एकः वर्तते देवदत्तः, क्रिये च द्वे स्तः, गच्छति इति गमनक्रिया, पठति इति पठनक्रिया। तत्र क्त्वा प्रत्ययः कस्मिन् अर्थे भवति इति विचारो विधातव्यः। क्त्वा प्रत्ययः भावे अर्थात् धातुवाच्ये व्यापारे अर्थे भवति, अव्ययकृतो भावे इति वचनात्। क्त्वा प्रत्ययः कस्मात् धातोर्भवति, क्त्वा प्रत्ययः पूर्वकालिक क्रियावाचकात् धातोर्भवति। तत्र विधायकं सूत्रं वर्तते समानकर्तृकयोः पूर्वकाले इति। अस्य सूत्रस्य अर्थः एवं भवति। समानकर्तृकयोर् धात्वोः यो धातुः पूर्वकालिकक्रियावाचकः तस्मात् धातोः क्त्वा प्रत्ययो भवति। यथा देवदत्तः पूर्वं पठति, देवदत्तः पश्चात् क्रीडति। अत्र पूर्वकालिकक्रियावाचकः पठधातुः वर्तते, तस्मात् धातोः क्त्वा प्रत्ययो भवति। अतः देवदत्तः पठित्वा क्रीडति इति एकं वाक्यं संजायते द्वयोः वाक्ययोः संयोगेन। अस्मिन् क्त्वा प्रत्यये कानि कानि कार्याणि धातोर्भवन्ति इति विचारणीयम्। तत्र क्त्वा प्रत्यये अनुबन्धाः के सन्ति इति प्रथमं विचार्यते। क्त्वा प्रत्यये ककारस्य इत्संज्ञा भवति, तस्य च लोपो भवति, त्वा इति शिष्यते। ककारस्य इत्संज्ञा अस्ति, अतः क्त्वा प्रत्ययः कित् भवति। अस्य प्रत्ययस्य कित्वफलम् एवं वर्तते। प्रत्ययस्य कित्वात् एतानि कार्याणि धातोर्भवन्ति। एकं कार्यं गुणाभावः, किङिति च इति सूत्रेण प्राप्तस्य गुणस्य निषेधः क्रियते। द्वितीयं वृद्ध्यभावः, किङिति च अनेनैव सूत्रेण प्राप्तायाः वृद्धेः निषेधः क्रियते। तृतीयं कार्यं सम्प्रसारणं, वचिस्वपि यजादीनां किति इति सूत्रेण ग्रहिज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति भृज्यतीनां इति च इति सूत्रेण च सम्प्रसारणं क्रियते। चतुर्थं कार्यं धातोः अनुनासिकलोपः, अनुदात्तोपदेश वनति तनोत्यादीनाम् अनुनासिकलोपो झलि किङिति इति सूत्रेण क्रियते। क्त्वा प्रत्ययस्य आर्धधातुक संज्ञा भवति, आर्धधातुकं शेषः इति सूत्रेण। आर्धधातुक संज्ञायाः फलं भवति ये धातवः सेटः सन्ति तेभ्यः धातुभ्यः परस्य वलादि प्रत्ययस्य इडागमो भवति। इट् टित् भवति, टित्वात् आद्यन्तौ टकितौ इति सूत्रेण प्रत्ययस्य आदिः अवयवो भवति। इडागमे कृते इत्वा
इति प्रत्ययरूपं संजायते। इडागम विषये अत्र अपवादोऽपि वर्तते। तथा हि उगन्तेभ्यः श्रीधातोश्च परस्य क्त्वा प्रत्ययस्य इडागमो न भवति। श्रुकः किति इति सूत्रेण इटः निषेधात्। यथा भूधातुः उगन्तः वर्तते, अतः अस्मात् सेटः अपि धातोः परस्य क्त्वा प्रत्ययस्य इडागमो न भवति। किंच कित्वात् धातोः गुणोऽपि न भवति। एवं च भूधातोः क्त्वा प्रत्यये गुणाभावे इडागमाभावे च भूत्वा इति रूपं संजायते। इदानीम् अजन्त धातुभ्यो क्त्वा प्रत्ययान्तानि रूपाणि कथं सिद्ध्यन्ति इत्यस्मिन् विषये विचार्यते। प्रथमं तावत् ज्ञातव्यम् अजन्तेषु ये धातवः सेटः सन्ति ते सन्ति ऊदन्ताः, ऋडीदन्ताः, यु, रु, क्ष्णु, शीं, स्नु, नु, क्षु, श्वी, ढीं, श्री, बृङ्, ब्रिञ च। एतेषु उगन्तेभ्यः श्रीधातोश्च इटो निषेधोऽस्ति श्रुकः किति इति सूत्रेण। अतः अजन्तेषु शीं, डीं, श्वी एभ्यः त्रिभ्यः एव धातुभ्यः उपदेशे पठितेभ्यः त्वा प्रत्ययस्य इडागमो भवति। नान्येभ्यः अनिति क्त्वी कित्वात् गुणाभावो भवति। अतः धातोः प्रत्यययोगे एव रूपं सिद्ध्यति। कानिचन रूपाणि उदाहरणरूपेण प्रदर्श्यन्ते। धातुः भूधातुः अस्मात् प्रत्ययः क्त्वा प्रत्ययः रूपं भूत्वा। अत्र किङिति च इति धातोः गुणो न भवति। श्रुकः किति इति प्रत्ययस्य इट् अपि न भवति। एवमेव चि धातोः क्त्वा प्रत्यये चित्वा इति रूपम्। अत्रापि धातोर्गुणो न। जि धातोः क्त्वा प्रत्यये जित्वा इति रूपं, गुणो न। स्मृ धातोः क्त्वा प्रत्यये स्मृत्वा इति रूपं, गुणो न। क्री धातोः क्त्वा प्रत्यये कृत्वा इति रूपं, धातोर्गुणो न। स्तु धातोः क्त्वा प्रत्यये स्तुत्वा इति रूपम्, अत्रापि धातोर्गुणो न भवति। एवं ह्री धातोः क्त्वा प्रत्यये हृत्वा इति रूपं, क्री धातोः क्त्वा प्रत्यये क्रीत्वा इति रूपं, नी धातोः क्त्वा प्रत्यये नीत्वा इति रूपं, तु धातोः क्त्वा प्रत्यये सुत्वा इति रूपं, या धातोः क्त्वा प्रत्यये यात्वा इति रूपं, ज्ञा धातोः क्त्वा प्रत्यये ज्ञात्वा इति रूपं भवति। सेटि क्त्वा प्रत्यये गुणनिषेधो न भवति। सेटि क्त्वा प्रत्यये परे गुणनिषेधो न भवति। यतो हि न क्त्वा सेट् इति सूत्रेण सेटः क्त्वः कित्वनिषेधः क्रियते। अतः एतादृशानां धातूनां रूपाणि एवं भवन्ति। यथा शी धातोः क्त्वा प्रत्यये इडागमे गुणे शयित्वा इति रूपं भवति। इकारस्य एकारो गुणः, एकारस्य च इकारे परे अयादेशः। एवं डी धातोः क्त्वा प्रत्यये डयित्वा इति रूपं, यद्गुणौ भवतः। श्वी धातोः क्त्वा प्रत्यये श्वयित्वा इति रूपं, इद्गुणौ भवतः। सर्वेभ्यः धातुभ्यः प्रेरणायाम् अर्थे णिचि प्रत्यये णिजन्तानि रूपाणि इकारान्तानि भवन्ति। ते सर्वे धातवः भवन्ति स्वनाद्यन्ता धातवः इति सूत्रेण। ते सर्वे सेटः भवन्ति। तेभ्यः परस्य क्त्वा प्रत्ययस्य इडागमे धातोः इकारस्य एकारे गुणे एकारस्य अयादेशे रूपाणि सिद्ध्यन्ति। यथा बोधि इति णिजन्तात् धातोः क्त्वा प्रत्यये बोधयित्वा इति रूपम्, अत्र इड्गुणौ भवतः। एवं चोरी इति णिजन्तात् धातोः क्त्वा प्रत्यये चोरयित्वा इति रूपम्, अत्रापि इड्गुणौ भवतः। विशेषः इडागमे कित्वा भावे धातोः इकारस्य
ह्रस्वस्य दीर्घस्य च इकारस्य गुणे एकारे अयादेशे रूपाणि सिद्ध्यन्ति। अजंत धातुषु यत्र प्रकृतेः अर्थात् धातोः केचन आदेशाः भवन्ति तेषां विषये इदानीं वक्तव्यम्। तत्र प्रथमं धातोः अन्त्यस्य ऋडीकारस्य ईर् इति आदेशो भवति। धातोः अन्त्यो य ऋडीकारः तस्य क्त्विपरे इत्वे रपरत्वे दीर्घे च कृते ईर् इति आदेशो भवति। तद् यथा क्री धातोः क्त्वा प्रत्यये कीर्त्वा इति रूपं भवति। अत्र ऋडीकारस्य इकारः रपरत्वम् इकारस्य दीर्घः। एवं त्रिधातोः क्त्वा प्रत्यये तीर्त्वा इति रूपम् अत्रापि ऋडिकारस्य इकारः रपरत्वम् इकारस्य च दीर्घो भवति। ओष्ठ्यपूर्वस्य ऋडिकारस्य ऊर् इति आदेशो भवति। धातोः अन्त्यात् ऋडिकारात् पूर्वं यदि ओष्ठ्यः पवर्गः भवति तदा ऋडिकारस्य उत्वे रपरत्वे दीर्घे च कृते ऊर् इति आदेशो भवति। यथा प्री धातुः वर्तते तत्र ऋकारात् पूर्वम् ओष्ठ्यः पवर्गः पकारः वर्तते। अतः तस्मात् धातोः क्त्वा प्रत्यये पूर्त्वा इति रूपं भवति। अत्र ऋडिकारस्य उकारः रपरत्वं दीर्घश्च भवति। एजन्तस्य धातोः क्त्वा प्रत्यये आकारः अन्तादेशो भवति। आदे च उपदेशे शिति इति सूत्रेण। यथा उपदेशे एजन्तः ग्लै धातुः वर्तते तस्य आत्वे ग्ला इति रूपं भवति। तस्मात् क्त्वा प्रत्यये ग्लात्वा इति रूपम्। एवं त्रयिङ् धातोः आत्वे त्रा तस्मात् क्त्वा प्रत्यये त्रात्वा। ध्यै धातोः आत्वे ध्या इति रूपं तस्मात् क्त्वा प्रत्यये ध्यात्वा इति रूपम्। म्लै धातोः आत्वे म्ला तस्मात् क्त्वा प्रत्यये म्लात्वा इति रूपम्। शनै धातोः आत्वे स्ना इति रूपं तस्मात् क्त्वा प्रत्यये स्नात्वा इति रूपं भवति। दो शो मेङ् एषां धातूनाम् आत्वे कृते आकारस्य इकारः आदेशोऽपि भवति। मा माङ् स्था एषां च धातूनाम् आकारस्य इकारः आदेशो भवति। सूत्रं वर्तते द्यति स्यति मा स्था मित्ति किति इति। क्त्वा प्रत्यये रूपाणि एवं सिद्ध्यन्ति। दो धातोः आत्वे दा इति रूपम् आकारस्य इत्वे धि इति रूपं तस्मात् क्त्वा प्रत्यये धित्वा इति रूपम्। एवं शो धातोः आत्वे सा इत्वे सि क्त्वा प्रत्यये सित्वा इति रूपम्। मेङ् प्रणिदाने भ्वादिः धातुः वर्तते तस्य आत्वे मा इति रूपं क्त्वा प्रत्यये इत्वे मि इति रूपं क्त्वा प्रत्ययान्तं मित्वा इति रूपं भवति। मा माने इति अदादिः धातुः वर्तते तस्य क्त्वा प्रत्यये इत्वे मित्वा इति रूपम्। माङ् माने शब्दे च अयं जुहोत्यादिः धातुः वर्तते अस्मात् आत्वे क्त्वा प्रत्यये आकारस्य इत्वे मित्वा इति रूपं भवति। एवं स्था धातोः क्त्वा प्रत्यये इत्वे स्थित्वा इति रूपम्। धा धातोः परस्मैपदिनः हा धातोश्च हि इति आदेशो भवति। दधातेर्हिः जहातेश्च क्त्वी इति सूत्राभ्याम्। गत्यर्थकस्य आत्मनेपदिनस्तु हा धातोः हात्वा इत्येव रूपं भवति। धा धातोः क्त्वा प्रत्यये हि आदेशे हित्वा इति रूपं भवति। ओहाक् त्यागे परस्मैपदिनः धातोः क्त्वा प्रत्यये हि आदेशे च हित्वा इति रूपं भवति। घूसंज्ञकाः दारूपाः धातवः सन्ति। डुदाञ् दाने इति जुहोत्यादिः, दाण् दाने भ्वादिः, देङ् रक्षणे भ्वादिः, दो अवखण्डने तिवादिः। एतेषाम् अनुबन्धलोपे एचः आत्वे च कृते दा इति रूपं जायते। तत्र दो इति दैवादिकस्य तु पूर्वम् एव इत्वम् उक्तम्। अन्येषां दा धातूनां
दत् इति आदेशो भवति दो दद् घोः इति सूत्रेण। तथा च रूपाणि एवं भवन्ति दानदाने भ्वादिः अस्मात् धातोः क्त्वा प्रत्यये दत् आदेशे दत्वा इति रूपम्। एवं डुदाय दाने जुहोत्यादिः अस्मात् अपि क्त्वा प्रत्यये दत् आदेशे दत्वा इति रूपम्। देङ् रक्षणे भ्वादिः अस्मात् क्त्वा प्रत्यये दत् आदेशे दत्वा इति रूपं भवति। दाप् दैपोः घुसंज्ञायाः अभावात् दत् आदेशो न भवति। दाप् लवने अदादिः धातुः वर्तते, दैप् शोधने भ्वादिः वर्तते। अनयोः अनुबन्धलोपे दैपः आत्वे दा इति रूपम् अस्ति, किन्तु दाधा घ्वदाप् इति सूत्रे अदाप् इति निषेधात् अनयोः घुसंज्ञा नास्ति, अतः दत् आदेशो न भवति। तस्मात् आभ्यां धातुभ्यां क्त्वा प्रत्यये दात्वा इत्येव रूपं भवति। ईत्वम् अपि आकारस्य भवति। गा धातोः पा धातोश्च आकारस्य ईकारः भवति। घु मा स्था गा पा जहातिसां हलि इति सूत्रेण। तद्यथा गै धातोः एचः आत्वे गा इति रूपं जायते, तस्मात् क्त्वा प्रत्यये आकारस्य ईकारे गीत्वा इति रूपं सिद्ध्यति। एवं पापाने इति धातोः क्त्वा प्रत्यये आकारस्य ईत्वे पीत्वा इति रूपं भवति, किन्तु पारक्षणे अदादिः धातुः वर्तते, अस्य ईत्वं न भवति, तस्य तु क्त्वा प्रत्यये पात्वा इत्येव रूपं सिद्ध्यति। इदानीं हलन्त धातुभ्यो रूपाणि क्त्वा प्रत्ययान्तानि कीदृशानि सिद्ध्यन्ति इति उच्यते। हलन्तेषु प्रथमं ये धातवः सेटः सन्ति तेषां धातूनां विषये चर्चा क्रियते। सेट् धातुभ्यः परस्य क्त्वः इडागमे टित्वात् आदौ इत्वा इति प्रत्ययरूपं जायते। तत्र धातौ इत्वा इति वर्णसम्मेलने रूपं सिद्ध्यति। तद्यथा पठ धातोः क्त्वा प्रत्यये इट् आगमे पठित्वा इति रूपम्। एवं तन् धातोः क्त्वा प्रत्यये इति तनित्वा, एध धातोः क्त्वा प्रत्यये इति एधित्वा, सेव धातोः क्त्वा प्रत्यये इति सेवित्वा, हस धातोः क्त्वा प्रत्यये इति हसित्वा, राज धातोः क्त्वा प्रत्यये इति राजित्वा, पत धातोः क्त्वा प्रत्यये इडागमे पतित्वा, अट धातोः क्त्वा प्रत्यये इडागमे अटित्वा, आस धातोः क्त्वा प्रत्यये इडागमे आसित्वा, खेल धातोः क्त्वा प्रत्यये इडागमे खेलित्वा, ईक्ष धातोः क्त्वा प्रत्यये इडागमे ईक्षित्वा, खाद धातोः क्त्वा प्रत्यये इडागमे खादित्वा, निंद धातोः क्त्वा प्रत्यये इडागमे निंदित्वा, चल धातोः क्त्वा प्रत्यये इडागमे चलित्वा, ज्वल धातोः क्त्वा प्रत्यये इडागमे ज्वलित्वा, नट धातोः क्त्वा प्रत्यये इडागमे नटित्वा। हलन्तेषु येषां धातूनाम् उपधा इक् अर्थात इकारः उकारः ऋडिकारः लृकारश्च वर्तते, तेषां धातूनां सेटि क्त्वी प्रायः उपधायाः गुणो भवति। इकारस्य एकारः, उकारस्य ओकारः, ऋडिकारस्य अर् इति च। यतोहि क्त्वः कित्वं निषिध्यते तत्र न क्त्वा सेट् इति सूत्रेण। कित्वनिषेधात् किङ् च इति गुणनिषेधो वृद्धिनिषेधोपि न प्रवर्तते। तद्यथा शिव धातुः इगुपधः वर्तते, अत्र उपधायाम् इकारः अस्ति। अस्मात् क्त्वा प्रत्यये इडागमे क्त्वः कित्वा भावात् इकारस्य एकारे गुणे सेवित्वा इति रूपं जायते। एवं वृत धातुः इगुपधः अस्ति, अत्र उपधायां ऋडिकारः वर्तते, अतः अस्मात् धातोः क्त्वा प्रत्यये इडागमे ऋडिकारस्य अर् इति गुणे वर्तित्वा इति रूपं जायते। एवं ईश धातुः इगुपधः अस्ति,
अत्र उपधा इकारः वर्तते। अस्मात् धातोः क्त्वा प्रत्यये इडागमे इकारस्य एकारे गुणे एषित्वा इति रूपं सिद्ध्यति। वृद्धधातुः इगुपधः अस्ति। अस्मात् धातोः क्त्वा प्रत्यये इडागमे ऋडिकारस्य अर् इति गुणे वर्धित्वा इति रूपं सिद्ध्यति। एवं भ्वादिगण पठितः बुध धातुः सेट् अस्ति। अस्मात् क्त्वा प्रत्यये इडागमे उकारस्य ओकारे गुणे बोधित्वा इति रूपं सिद्ध्यति। तथैव शुभ धातुः इगुपधः अस्ति। अस्मात् क्त्वा प्रत्यये इडागमे उकारस्य ओकारे गुणे शोभित्वा इति रूपं सिद्ध्यति। रुच धातुः इगुपधः अस्ति। क्त्वा प्रत्यये इडागमे उकारस्य ओकारे गुणे रोचित्वा इति रूपं सिद्ध्यति। तुड धातुः इगुपधः अस्ति। तस्मात् क्त्वा प्रत्यये इडागमे उकारस्य ओकारे गुणे तोडित्वा इति रूपं भवति। गुप धातोः क्त्वा प्रत्यये इडागमे उकारस्य ओकारे गुणे गोपित्वा इति रूपं सिद्ध्यति। कुप धातोः क्त्वा प्रत्यये इडागमे उकारस्य ओकारे गुणे च कोपित्वा इति रूपं सिद्ध्यति। केचन धातवः सन्ति येभ्यः परः सेट् अपि क्त्वा कित् भवति। तत्र कित्वनिषेधो न प्रवर्तते। यतो हि सूत्रं वर्तते मृड मृद गुध कुश क्लिश वद वसः क्त्वा इति। अनेन सूत्रेण सूत्रे गणितधातुभ्यः परः सेट् अपि क्त्वा किद् भवति। एवमेव रुद विद मुष ग्रहि स्वपि प्रच्छः संश्च इति सूत्रेण तत्र परिगणितधातुभ्यः परः सेट् क्त्वा किद् भवति। अतः तत्र कित्वकार्यं गुणनिषेधः सम्प्रसारणं च भवति। तथा हि कानिचित् रूपाणि उदाहरणरूपेण प्रदर्श्यन्ते। मृड धातुः तुदादिः वर्तते। अस्मात् क्त्वा प्रत्यये इडागमे कित्वात् गुणनिषेधे मृडित्वा इति रूपम्। मृद धातुः क्षोदे अर्थे क्रियादिः वर्तते। अस्मात् क्त्वा प्रत्यये इडागमे गुणनिषेधे मृदित्वा इति रूपम्। गुध रोषे धातुः क्रियादिः। तस्मात् क्त्वा प्रत्यये इडागमे गुणनिषेधे गुधित्वा इति रूपम्। गुध परिवेष्टने दिवादिः। अस्मात् क्त्वा प्रत्यये इडागमे गुणनिषेधे गुधित्वा इति रूपम्। कुश निष्कर्षे क्रियादिः। अस्मात् क्त्वा प्रत्यये इडागमे गुणनिषेधे कुशित्वा इति रूपम्। एवं क्लिश उपतापे दिवादिः। तस्मात् क्त्वा प्रत्यये इडागमे गुणनिषेधे क्लिशित्वा इति रूपम्। वद व्यक्तायां वाचि अयं भ्वादिः वर्तते। अस्मात् क्त्वा प्रत्यये इडागमे संप्रसारणे वकारस्य उकारे उदित्वा इति रूपं भवति। अत्रापि गुणनिषेधो भवति। वस निवासे भ्वादिः। अस्मात् क्त्वा प्रत्यये वसति क्षुधोरिट् इति सूत्रेण इति गुणनिषेधे संप्रसारणे वकारस्य उकारे उषित्वा इति रूपं सिद्ध्यति। तथैव रुद् धातुः अश्रुविमोचने अदादिः वर्तते। अस्मात् क्त्वा प्रत्यये इडागमे गुणनिषेधे रुदित्वा इति रूपम्। विदज्ञाने अदादिः सेट् वर्तते। अस्मात् क्त्वा प्रत्यये इडागमे गुणनिषेधे विदित्वा इति रूपम्। मुषस्तेये क्रियादिः। क्त्वा प्रत्यये इडागमे गुणनिषेधे मुषित्वा इति रूपम्। ग्रह उपादाने क्रियादिः। अस्मात् क्त्वा प्रत्यये इडागमे संप्रसारणम् अत्र रेफस्य ऋकारः भवति। इटो दीर्घोऽपि भवति। ग्रहो लिटि दीर्घः इति सूत्रेण अतः गृहीत्वा इति रूपं सिद्ध्यति। एवं सेटः त्वः कित्वविकल्पः अपि कुत्रचित् भवति तदपि अस्माभिः विचार्यते। केचन धातवः सन्ति येभ्यः परस्य सेटः त्वः कित्वं विकल्पेन भवति। तद्यथा नोपधात्थफान्ताद् वा इति सूत्रेण थकारान्त फकारान्ताः ये नकारोपधाः धातवः सन्ति
तेभ्यः परस्य सेटः क्त्वः कित्वविकल्पः भवति। एवं वञ्चि लुञ्च ऋतश्च इति सूत्रेण वञ्च लुञ्च ऋडितधातुभ्यः परस्य क्त्वः कित्वविकल्पो भवति। तथैव त्रिषि मृषि कृषेः काश्यपस्य इति सूत्रेण त्रिषादिधातोः परस्य क्त्वः कित्वं विकल्पेन भवति। रलो व्युपधाद्धलादेः संश्च इति सूत्रेण इकारोपधाः उकारोपधाश्च ये रलन्ताः अर्थात यकारांत वकारांत भिन्न हलन्ताः धातवः सन्ति तेभ्यः परस्य क्त्वः कित्वं विकल्पेन भवति। तद्यथा उदाहरणानि श्रन्थ विमोचन प्रतिहर्षयोः धातुः वर्तते अस्मात् क्त्वा प्रत्यये इति कित्वपक्षे न लोपे रूपं भवति स्रथित्वा कित्वा भावे तु स्रन्थित्वा इति रूपम्। एवं गुम्फ धातुः संदर्भे अर्थे क्रियादिः वर्तते ग्रन्थे अर्थे तुदादिः वर्तते अस्मात् क्त्वा प्रत्यये इडागमे कित्वपक्षे न लोपे गुफित्वा इति रूपं कित्वा भावे गुम्फित्वा इति रूपम्। वञ्च धातुः गत्यर्थः अस्ति भुवादिः तस्मात् क्त्वा प्रत्यये इडागमे न लोपे कित्वपक्षे वचित्वा इति रूपं कित्वा भावे वञ्चित्वा। लुञ्च अपनयने भुवादिः वर्तते अस्मात् क्त्वा प्रत्यये इडागमे कित्वपक्षे न लोपे लुचित्वा इति रूपं कित्वा भावे तु लुञ्चित्वा इति रूपम्। ऋडित घृणायां सौत्रः धातुः वर्तते अस्मात् क्त्वा प्रत्यये इडागमे गुणाभावे कित्वपक्षे ऋडितित्वा इति रूपं कित्वा भावपक्षे गुणे अर्थित्वा इति रूपं भवति। मित्राणि एवं प्रकारेण अस्मिन् पाठे अस्माभिः अवगतं यत् क्त्वा प्रत्ययः कदा भवति कस्मिन् अर्थे भवति कस्मात् धातोर्भवति किंच धातुषु ये अजन्ताः धातवः सन्ति तेष्वपि ये सेटः धातवः सन्ति तेभ्यः क्त्वा प्रत्यये रूपाणि कथं सिद्ध्यन्ति तत्र विशेषकार्याणि कानि भवन्ति इति विचारितम्। एवं अजन्त धातुषु ये अनिटः धातवः सन्ति तेभ्यः क्त्वा प्रत्यये यादृशानि रूपाणि सिद्ध्यन्ति तानि सोदाहरणं प्रदर्शितानि। किंच हलन्तेषु अपि ये धातवः सेटः सन्ति तेषां धातूनां क्त्वा प्रत्यये इडागमे यत्र सेटः क्त्वः कित्वं निषिध्यते तेषां धातूनां यत्र च सेटः क्त्वः कित्वं विकल्पेन भवति तेषाम् अपि धातूनां सोदाहरणं क्त्वा प्रत्ययान्तानि रूपाणि अत्र अस्माभिः प्रदर्शितानि। अस्मिन् अग्रिमे पाठे अस्माभिः अस्मिन् विषये एव अग्रे विचारयिष्यते यत् हलन्तेषु धातुषु ये धातवः अनिटः सन्ति तेभ्यः धातुभ्यः क्त्वा प्रत्यये धातूनां कानि कानि विशेषकार्याणि भवन्ति कुत्र कुत्र के आदेशाः भवन्ति ते सर्वेपि कार्यविशेषाः अस्माभिः विचारयिष्यन्ते। अतः हलन्तेषु अनिटां धातूनां केषां केषां कीदृशानि क्त्वान्तानि रूपाणि भवन्ति इत्यपि अग्रिमे पाठे अस्माभिः विज्ञास्यते। अयं पाठः अत्रैव पूर्णतां याति। भवद्भ्यः सर्वेभ्यो धन्यवादाः।